हे राम हरे राम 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 हरे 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 कृष्ण हरे कृष्ण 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 हरे हरे ॐ नमो भगवते वासुदेवाय ॐ नमो भगवते वासुदेवाय ॐ नमो भगवते वासुदेवाय अथ प्रथमस्कन्दे चतुर्थोऽध्याय व्यास उवाच इदिब्रुवाणं संस्तूय मुनीनां दीर्घसत्रिणां वृद्ध कुलपतिः सूतं बह्रज शौनकोऽब्रवील् शौनकौ वाच सूतसूतमहाभाग वदनोवदताम्बरा कथां भागवतीं पुण्यां यदाह भगवान् शुक कस्मिन् युगे प्रवृत्तेयम् स्थाने केन हेतुना कुतः सञ्जोदितः कृष्णा कृतवान् संहितां मुनि तस्य पुत्रो महायोगी समदृङ्निर्विकल्पक एकान्दमदिरुन्निद्रो गूढो मूठ इवेयते दृष्ट्वानुयान्दमृषिमात्मजमप्यनग्नम् देव्यो ह्रिया परितथुर्न सुतस्य चित्रम् तद्वीक्ष्य पृच्छति मुनो जगदुस्तवास्ति स्त्री पुम्भिता न तु सुतस्य विविक्तदृष्टेः कथमालक्षितः पौरय्य कुरुजाङ्गलान् उन्मत्तमूकजडवल् विचरन् गजसाह्वये कथं वा पाण्डवे यस्य राजऋषेर्मुनिना सह संवाद समभूत्तात यत्रैषा सात्वती श्रुति स सा गोदोहनमात्रं हि गृहेषु गृहमेथिनाम् अवेक्षते महाभाग तीर्थीकुर्वन्स्तदाश्रमम् अभिमन्युसुतं सूत प्राहुर्भागवतोत्तमम् तस्य जन्म महाश्चर्यम् कर्माणि च गृणीहि ना स सम्राट् कस्य वा हेतो पाण्डूनां मानवर्धन प्रायोपविष्टो गङ्गायाम् अनादृत्याधिराश्रियम् नमन्ति शिवाय हानियधनानि शत्रव कथं स वीर श्रियमङ्गदुस्त्यजां युवेशतोल्स्रष्टुमहो सहासुभि शिवाय लोकस्य भवाय भूतये य उत्तमश्लोकपरायणा जनाः जीवन्दिनात्मार्थमसौ पराश्रयम् मुमोच निर्विद्य कुतः कलेबरम् तल्सर्वं नः समाचक्ष्व पृष्टो यदिह किञ्चन मन्ये त्वां विषये वाचां स्नातमन्यत्र छन्दसाल् सूत उवाच द्वापरे समनुप्रापते तृतीये युगपर्यये जातः पराशराद्योगी वासव्यां कलया हरेः स कदाचित् उपस्पृश्य जलं शुचि विविक्तदेश आसीन उदिते रविमण्डले परावरज्ञः सर्षि कालेनाव्यक्तरं हसा युगधर्मव्यतिकरं प्रापदं भुवि युगे युगे भौतिकानां च भावानां शक्तिह्रासं च तत्कृतम् अश्रद्दधानान्निस्सत्त्वान् दुर्मेधान् ह्रसितायुषाम् दुर्भगांश्च जनान् वीक्ष्य मुनिर्दिव्येन चक्षुषाम् सर्ववर्णाश्रमाणां यद् दध्यौहितममुखदृक् चादृहोत्रम् कर्म शुद्धम् प्रजानाम् वीक्ष्य वैदिकम् व्यदथात्यज्ञसन्दत्यै वेदमेकम् चतुर्विधम् ऋग्यजुःसामाथर्वाख्याम् േശ്ചര ഉദ്ധൃതപുരാണ പഞ്ചമോ വേദ ഉച്ച തേദരപ്പൈല സമഗോ ജൈമിനിക്കവി വൈശംബാകോ നിഷാത്ത യജുഷാ മു അഥർവാഗിരസമാസീൽ സുമന്ദുദരുണോ മുനിഹാസപുരാ पितामे रोमहर्षणा त दर्शयो वेदम् स्वं स्वं कथा शिष्यैः प्रशिष्यै तच्छिष्यै वेदास्ते शाखिनो भवन् त एव वेदा दुर्मेधय्य धार्यन्ते पुरुषैर्यथाम् एवम् चकार भगवान् व्यासः कृपणवत्सलाम् स्त्रीशूद्रद्विजबन्धूनाम् त्रीणः श्रुतिगोचरा कर्म श्रेयसि मूढानां श्रेय एवम् भवेदिह इति भारतमाख्यानम् कृपया मुनिना कृतम् एवम् प्रवृत्तस्य सदा भूतानाम् श्रेयसि द्विजां सर्वात्मकेनापि यदा ततः नादिप्रसीदधृतयां सरस्वत्यास्तडेषु च वितर्कयन्विविक्तस्थाम् इदम् प्रोवाच धर्मध्रतव्रतेन हिमयां छन्दांसि गुरवोऽग्नया मानिता निर्व्यलीकेन गृहीतं चानुशासनं भारतव्यपदेशेन ह्याम्नायार्थश्च दीरिशिताम् ദൃശ്യത്തെ യത്രീ ശൂദ്രാതിരപ്പുത അത മേദൈ ഹ്യോഹിയത്മാൈവാത്മന വിഭോ അസമ്പന്ന ഇവാദി ബ്രഹ്മവർച്ച സപ്തം കിം വാ ഭാഗവധർ നാണ നിരുയാ പരമഹംസാ त एव ह्यच्युतप्रिया खिलमात्मानं मन्यमानस्य खिद्यदा कृष्णस्य नारदोऽभ्यागाद् आश्रमं प्रागुदाहृतं तमभिज्ञाय सहसा प्रत्युत्थायागदं मुनिः नारदं सुरपूजितम् ശ്രീമദ്ഭാഗവത മഹാപുരാണേ പാരമഹംസീയാം സംത പ്രഥമസ്കന്ദേ നൈമിഷീയോ ചുർത്ഥോധ്യാംോവിത്ത ഗോവിഗോവി